अथ सप्तमोऽध्यायः प्रारभ्यते। अश्वत्थामा द्वारा द्रौपदी के पुत्रों का मारा जाना और अर्जुन के द्वारा अश्वत्थामा का मान मर्दन। शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतम् तथा किमकरोद् विभुः। सूत उवाच ब्रह्मनद्यां सरस्वत्याम् आश्रम पश्चिमे तटे शम्याप्रास इति प्रोक्ता ऋषीणाम् सत्रवर्धनः। तस्मिन् स्व आश्रमे व्यासो बदरे शल्नमण्डिते आसेनोप उपस्पृश्य प्रणिदद्यो मनः स्वयम् भक्तियोगेन मनसे सम्यक् प्राणिहिते मले। अपश्यत् पुरुषम् पूर्वम् मायाम् च तदपाश्रयाम् यया सम्मोहितो जीव आत्मानम् त्रिगुणात्मकम् परोऽपि मनुतेनर्थम् तत्कृतम् चाभिपद्यते। अनर्थोपशमम् साक्षात् भक्तियोगमदोक्षजे लोकस्याजानतो विद्वांस् चक्रे सत्त्वत् संहिता यस्याम् वै श्रूयमाणायाम् कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापः। स संहिता भागवतीम् कृत्वानुक्रम्य चात्मजम् शुकमध्यापयामास निवृत्तिनिरतम् मुनिः। शौनक उवाच स वै निवृत्तिनिरत सर्वत्रोपेक्षको मुनिः कस्य वा बृहति मेतात् आत्मा रामसमभ्यसत्। सूत उवाच आत्मा रामश्च मुनयो निर्ग्रन्थ अप्यरुक्रमे कुर्वन्त्यहेतु किम् भक्तिम् इत्थम् भूतगुणो हरिः। हरिर्गुणाक्षिप्तमते भगवान् बादरायणिः अद्य गान्महदाख्यानम् नित्यम् विष्णुजनप्रियः। परीक्षितोत्तराजर्षे जन्म कर्म विलापनम् संस्था च पाण्डुपुत्राणाम् वक्षे कृष्णकथोदयम्। यथा मृधे कौरवसृञ्जयानाम् वीरेष्वथो वीरगतिम् गतेषु वृकोदरा विद्धगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुप्रियम् द्रोणिरते स्म पश्यन् कृष्णासुतानाम् स्वपताम् शिरांसे उपाहरद् विप्रियमेव तस्य जुगुप्सितम् कर्म विगर्हयन्ते। माता शिशूनाम् निधनम् सुतानाम् निशम्य घोरम् परितप्यमाना तदा रुदद्वाष्पकलाकुलाक्षे ताम् सान्त्वयन्नाह किरीटमाले। तदा शुचस्ते प्रमृजामि भद्रे यद् ब्रह्मबन्धो शिर आततायिनः गाण्डीव मुक्तिर्विशिखेरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्रा इति प्रियाम्बलगु विचित्र जल्पैः ससान्त्वयत्वाच्युतमित्रसूतः। अन्वाद्रवद्दंशित उग्रधन्वा कपिध्वजो गुरुपुत्रम् रथेन तमापतन्तम् स विलक्ष्य दूरात् कुमारहोद्विग्नमना रथेन पराद्रव प्राणपरिप्सुरुर्भ्याम् यावद्गमम् रुद्रभयाद्यथार्कः। यदा शरणमात्मानम् ऐक्षत श्रान्तवाजिनम् अस्त्रम् ब्रह्मशिरो मेने आत्मतारम् द्विजात्मजः अथोपस्पृश्य सलिलम् सन्दधे तत्समाहितः अजानन्नुपसंहारम् प्राणकृच्छ उपस्थिते। ततः प्रादुष्कृतम् तेजः प्रचण्डम् सर्वतो दिशम् प्राणापदमभिप्रेक्ष्य विष्णुम् जिष्णुरुवाचः। अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानामभयङ्कर त्वमेको दह्यमानानाम् मपवर्गोऽसि संसृते त्वमाद्य पुरुषः साक्षात् ईश्वर प्रकृते परः मायाम् व्युदस्य चिच्छक्त्या कैवल्ये स्थित आत्मने स एव जेव लोकस्य माया मोहित चेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणम् तथायम् चावतारस्ते भुवो भारजिहिर्षया स्वानाम् चानन्यभावानाम् मनुध्यानाय चास्य कृत् किमिदम् स्वित्कुतो वेते देवदेव न वेद्म्यहम् सर्वतो मुखमायाते तेजः परमदारुणम्। श्रीभगवानुवाच वेत्थेदम् द्रोणपुत्रस्य ब्राह्ममस्त्रम् प्रदर्शितम् नैवासो वेद संहारम् प्राणबाधो उपस्थिते
न यस्यान्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणम् जयस्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तम् फाल्गुनः पर्वेरः स्पृष्ट्वा पस्तं परिक्रम्य ब्राह्म्यम् ब्राह्माय सन्दधे। सङ्घात्यान्योन्यमुभयो तेजसे शरसंवृते आवृत्य रोदसेखं च ववृधातिर्कवह्निवत्। दृष्ट्वा स्त्रतेजस्तुतयो स्त्रीलोकान् प्रदहन् महत्। दह्यमाना प्रजा सर्वाः सांवर्तकमसंसत प्रजोपप्लवमालक्ष्य लोकव्यतिकरम् च तम् मतम् च वासुदेवस्य सञ्जहारार्जुनोद्वयम्। तत आसाद्य तरसा दारुणम् गौतमे सुतम् बबन्धामर्षताम् राक्ष पशुम् रशनया यथा। शिबिराय निषेदन्तम् दाम्नाम् बद्ध्वा रिपुम् बलात् प्राहार्जुनम् प्रकुपितो भगवानम् भुजेक्षणः। मैनम् पार्थार्हसे त्रातुम् ब्रह्मबन्धुमिमम् जहे। योऽसावनागस सुप्तान् अवधेन् निशिबालकान् मत्तम् प्रमत्तमुन्मत्तम् सुप्तम् बालम् स्त्रियम् जडम्। प्रपन्नम् विरथम् भेतम् न रिपुम् हन्ति धर्मवित् स्वप्राणान् य परप्राणे प्रपुष्णात्यघृणखलः। तद्वदस्तस्य हि श्रेयो यद्दोषाद्यात्यधः पुमान्। प्रतिश्रुतम् च भवता पाञ्चाल्ये शृण्वतो मम। आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यताम् पाप आतताय्याम् मबन्धुः। भर्तुश्च विप्रियम् वीर कृतवान् कुलपांसनः। एवम् परेक्षता धर्मम् पार्थ कृष्णेन चोदितः। नच्छद्दन्तु गुरुसुतम् यद्यप्यात्महनम् महान् अथोपेत्य स्वशिबिरम् गोविन्दप्रियसारथिः। न्यवेदयत्तम् प्रियायै शोचन्त्या आत्मजान् हतान्। तताहृतम् पशुवत्पाशबद्धम् अवाङ्मुखम् कर्म जुगुप्सितेन। निरीक्ष्य कृष्णापकृतम् गुरोस्तुतम् वामस्वभावा कृपया न नाम च। उवाच च सहन्त्यस्य बन्धनानयनम् सते। मुच्यताम् मेषा ब्राह्मणो नितराम् गुरुः। सरहस्यो धनुर्वेद सविसर्गोपसंयमः। अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते। तस्यात्मनोर्धम् पत्न्यास्ते नान्वगाद्वीरसुकृपे। तद्धर्मज्ञ महाभाग भवद्भिर्गौरवम् कुलम् वृजिनम् नार्हते प्राप्तुम् पूज्यम् वन्द्यमभिक्षणशः। मारोदेदस्य जननी गौतमे पतिदेवता यथाहमृतवत्सार्ता रोदिम्यश्रुतमुखी मुहुः। ये कोपितम् ब्रह्मकुलम् राजन्ये रजितात्मभिः तत्कुलम् प्रदहत्यासु सानुबन्धम् सुचार्पितम्। सूत उवाच धर्म्यम् न्यायम् सकरुणम् निर्व्यलेकम् समम् महत्। राजा धर्मसुतो राज्ञा प्रत्यनन्दद्वचो द्विजाः। नकुलः सह देवश्च युयुधानो धनञ्जयः। भगवान् देवकी पुत्रो ये चान्ये याश्च योषितः। तत्राहमर्षितो भीमः तस्य श्रेयान् वद स्मृतः। न भर्तुर्नात्मनश्चार्थे योहन सुप्तान् शिशून् वृथा। निशम्य भीम गदितम् द्रौपद्याश्च चतुर्भुजः। आलोक्य वदनम् सख्यो हृदमाह हसन्निव। श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्या आतताये वदार्हणः। मयेवोभयमाम्नातम् परिपाह्यनुशासनम् कुरु प्रतिश्रुतम् सत्यम् यत्तत् सान्त्वयता प्रियाम्। प्रियम् च भीमसेनस्य पाञ्चाल्याम् मह्यमेव च। सूत उवाच अर्जुन सहसाज्ञाय हरिर्हार्दमथासिना। मणिम् जहार मूर्धन्यम् द्विजस्य सह मूर्धजम्। विमुच्य रशनाद्बद्धम् बालहत्या हतप्रभम्। तेजसा मणिना हीनम् शिबिरान्निरयापयत्। वपनम् द्रविणादानम् स्थानान्निर्यापणम् तथा। एष हि ब्रह्मबन्धूनाम् वधो नान्योऽस्ति दैहिकः। पुत्रशोकातुरा सर्वे
पाण्डवासः कृष्णया स्वानामृतानां यत्कृत्यम् चक्रुर्निर्हरणादिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रोणिनिग्रहो नाम 7मोऽध्यायः।